गुणातीतं परब्रह्म व्यापकं भूतरेश्वरं गोकुलानन्ददातारं वन्दे गोवर्धनं गिरिं गोलोकाधिपतिं कृष्ण विग्रहं परमेश्वरं चतुष्पदार्थदं नित्यं वन्दे गोवर्धनं गिरिं नानाजन्मकृतं पापं दहेत्तूलं हुताशनः कृष्णभक्तिप्रदं शश्वते वन्दे गोवर्धनं गिरिं सदानन्दं सदा वन्द्यं सदा सर्वार्थसाधनं साक्षिणं सकलाधारं वन्दे गोवर्धनं गिरिं सुरूपं स्वस्तिकासीनं सुनासाग्रं कृतेक्षणं ध्यायन्तं कृष्णकृष्णेति वन्दे गोवर्धनं गिरिं विश्वरूपं प्रजाधीशं वल्लवी वल्लभप्रियं वक्वलप्रियमात्मानं वन्दे गोवर्धनं गिरिम् आनन्दकृत्सुरासीश कृतसंभारभोजनं महेन्द्रमदहन्तारं वन्दे गोवर्धनं गिरिं कृष्णलीलारसाविष्टं कृष्णात्मानं कृपाकरं कृष्णानन्दप्रदं साक्षात् वन्दे गोवर्धनं गिरिं गोवर्धनाष्टकमिदं यः पठेत् भक्तिसंयुतः तन्नेत्रगोचरो याति कृष्णो गोवर्धनेश्वरः इदं श्रीमद्घनश्याम नन्दनस्य महात्मनः ज्ञानिनो ज्ञानिरामस्य कृतिर्विजयतेतराम् इति श्रीगोवर्धनाष्टकं सम्पूर्णम्।